पितृसूक्त उदीरतामवर उत्परास उन्मध्यमाः पितरः सोम्यासः। असुं य ईयुरवृका ऋतज्ञास्ते नोऽवन्तु पितरो हवेषु। इदं पितृभ्यो नमो अस्तवज्ञये पूर्वासो य उपरास ईयुः। ये पार्थिवे रजस्या निषत्ता ये वा नूनं सुवृजनासु विक्षु। आहं पितृन् त्वसुविदत्रा अवित्सीनपातं च विक्रमणं च विष्णोः। बर्हिषदो ये स्वधया सुतस्य भजन्त पितवस्त इहागमिष्ठाः। बर्हिषदः पितर उत्यर्वागिमा वो हव्या चत्क्रुमा जुषध्वम्। त आगतावसा शन्तमेनाथा नः शं योरपोदधात। उपहुताः पितरः सोम्यासो बर्हिषेषु निधिषु प्रियेषु। त आगमन्तु त इह श्रुवन्त्वधि ब्रुवन्तु ते अवन्त्वस्मान्। आचा जानु दक्षिणतो निषद्येमं यज्ञमभिगृणीत विश्वे। मा हिंसिष्ट पितरः केनचिन्नो यद्व आगः पुरुषता कराम। आसिनासो अरुणिनामुपस्थेरयिं धत्त दाशुषे मर्त्याय। पुत्रेभ्यः पितरस्तस्य वस्वाः प्रयच्छत त इहोर्जं दधात। येन पूर्वे पितरः सोम्यासो नुहिरे सोमपीथं वसिष्ठाः। तेभिर्यमः संरराणो हविंशुषन्नुषद्भिः प्रतिकाममत्तु। ये तातृषुर्देवत्रा जेहमाना होत्राविदस्तोमतष्टासो अर्कैः। आग्नेया हि सुविदत्रेभिरर्वाङ्सत्यैः कव्यैः पितृभिर्धर्मसद्भिः। ये सत्यासो हविरदो हविष्पा इन्द्रेण देवैः सरथं दधानः। आग्नेया हि सहस्रं देववन्द्यैः परैः पूर्वैः पितृभिर्धर्मसद्भिः। अग्निष्वात्ताः पितर एह गच्छत सदा सदा सदत सुप्रणीतयः। अत्ता हविंषि प्रयतानि बर्हिष्यथा रयिं सर्ववीरं दधातन। त्वम् अग्न इळतो जातवेदो वाण्ढ्यव्यानि सुरभिणी कृत्वी। प्रादः पितृभ्यः स्वधया ते अक्षन्नधि त्वं देव प्रयता हविंषि। ये चेह पितरो ये च नेहयांश विद्म या ऊच न प्रविद्म। त्वं वेत्थ यति ते जातवेदः स्वधाभिर्यज्ञं सुकृतं जुष्यस्व। ये अग्निदग्धा ये अनग्निदग्धा मध्ये दिवः स्वधया मादयन्ते। तेभिः स्वराळसुनीतिमेतां यथा वशं तन्वं कल्पयस्व।